सभी लोग हवन छोड़ेंगे, अब आपको बताएंगे घी छोड़ेंगे डायरेक्ट देव सब लोग साकल्य छोड़ेंगे और ये घी छोड़ते रहेंगे। अद्य पूर्णमाशानां मासोत्तमे महामंगलमासोत्तमे शुभे ग्रह गुरुग्रह विशेषण विशेषतायां शुभमुहूर्तौ यथा राशि देवगुरुं शेषु ग्रहेषु यथा यथा स्थाने विदेशामग्रेभिः मासानां मासोत्तमे महामंगलमासोत्तमे शुभे ग्रह गुरुग्रह विशेषण विशेषतायां शुभमुहूर्ते यथा राशि देवगुरुं शेषु ग्रहेषु यथा यथा स्थाने विदेशामग्रेभिः अपना अपना नाम गोत्र, अपनी अपनी कामना सभी लोग ले लेंगे अपने अपने मन में, अपना नाम गोत्र और कामना। अब चलेंगे, अब साकल्य छोड़ेंगे हवन। हरि ओम गणानंत्वा गणपति वंगवामहे प्रियानंद प्रियपति वंगवामहे निधीरंद्वा निधपति वंगवामहे वशोमजाहमजानि गणपतं मातमजाशि गणपतं माह हम गंगणपतये स्वाहा। ॐ अम्बे अम्बिके अम्बालिके नमानयति कृष्णनाशाश्वकः सौभद्रिकां काम्बेलवासनिं महा श्रीगौर्यै स्वाहा। ं तद्वयामि ब्राह्मणावन्दमानस्तदातुस्तै यजमानोर्मिहीनमानवरुणेन दोधर्षगं सुवरप्रमोभिः अपां पदै वरुणाय नमः स्वाहा। ॐ अकृष्णैर्जमतमानो निवेशयन्नामृतञ्चहिर्निशमिदारथेन देवो जातिभुवन्यान्वसन्धेतं महा सूर्यद्रवक्त्रेभ्यो नमः स्वाहा। ॐ वशोः पवित्रवशसाधधां वशोः तादृधामाः देवस्तवितं वशोः पवित्रण सूरक्षमुक्तिविदेशं षोडशमातृकेभ्यो नमः स्वाहा। हं त्रैश्यते लक्ष्मीश्वरान्बहोरात्रि पार्थिवनक्षत्राण रूपः व्याप्तं वैखाणाय सर्वलोकं वैखाणाः। हं त्रिसप्तमातृकेभ्यो नमः स्वाहा। हं इष्टदेवताभ्यो नमः स्वाहा। हं कुलदेवताभ्यो नमः स्वाहा। हं ग्रामदेवताभ्यो नमः स्वाहा। हम सर्वेभ्यो देवेभ्यो नमः स्वाहा। हम सर्वेभ्यो ब्राह्मणेभ्यो नमः स्वाहा। हम उमामहेश्वराभ्यां नमः स्वाहा। हम लक्ष्मीनारायणाभ्यां नमः स्वाहा। हम श्रीवास्तुदेवताभ्यो नमः स्वाहा। हम श्रीभौमाय नमः स्वाहा। हम श्रीचन्द्रमसै नमः स्वाहा। ॐ स्थानदेवताभ्यो नमः स्वाहा। ॐ कुलदेवताभ्यो नमः स्वाहा। ॐ ग्रामदेवताभ्यो नमः स्वाहा। सर्वेभ्यो देवेभ्यो नमः स्वाहा। ॐ नमो भगवते वासुदेवाय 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 स्वाहा। ॐ भौमाय स्वाहा। ॐ चन्द्रमसै स्वाहा। ॐ श्रीवास्तुदेवताभ्यो नमः स्वाहा। ॐ श्रीस्थानदेवताभ्यो नमः स्वाहा। ॐ श्रीसीतारामाभ्यां नमः स्वाहा। उर्मिलालक्ष्मणाभ्यां नमः स्वाहा। ॐ श्रीवास्तुदेवताभ्यो नमः स्वाहा। ॐ चन्द्रमसै स्वाहा। ॐ श्रीवास्तुदेवताभ्यो नमः स्वाहा। ॐ श्रीसोमाय स्वाहा। ॐ भौमाय स्वाहा। ॐ अग्नै स्वाहा। ॐ पृथिवे स्वाहा। ॐ सूर्यनारायणाय स्वाहा। ॐ चन्द्रमसै स्वाहा। ॐ श्रीवास्तुदेवताभ्यो नमः स्वाहा। ॐ श्रीसीतारामाभ्यां नमः स्वाहा। ॐ वरुणदेवताभ्यो नमः स्वाहा। श्री गोवर्धनाय नमः स्वाहा। ओम श्री सोमायी स्वाहा। ओम श्री मृदुंजायी स्वाहा। ओम श्री राघम्बरायी स्वाहा। ओम श्री वास्तुदेवताभ्यो नमः स्वाहा। ओम सर्वेभ्यो देवेभ्यो नमः स्वाहा। ओम सर्वेभ्यो ब्राह्मणेभ्यो नमः स्वाहा। ओम उमामहेश्वराभ्यां नमः स्वाहा। ओम श्री लक्ष्म्यै स्वाहा। ओम श्री सरस्वत्यै स्वाहा। ओम श्री दिगंबराय स्वाहा।